नमो नमः। अद्य अग्रिमे पाठे चलामः। द्विशब्दो नित्यं द्विवचनान्तः। द्विशब्दो द्वित्वबोधकः अस्ति। त्यदादि नामः वृत्तिः। एषां अकारो अन्तादेशः स्यात् विभक्तौ। सूत्रस्य अस्य व्याख्यां कुर्मः अष्टन आविभक्तौ इत्यतः विभक्तौ इति पदम् अनुवर्तते। एषां अर्थात् त्यदादि नाम। त्यद् आदिर्येषाम् इति विग्रह अलोन्त्यस्य इति परिभाषया अन्तादेशः लभ्यते, तेन सूत्रार्थो लभ्यते। त्यदादीनाम् अर्थात् त्यत् तद् यत् एतद् इदम् अदस् एक द्वि येषां विभक्तौ परे सति अकारो अन्तादेशः स्यादिति सूत्रार्थः। अर्थात् अत्र भाष्यकार मतेन उत च वार्तिककार मतेन च द्विपर्यन्तानामेव इष्टिः, अर्थात् त्यदादीनां यत् तत् यत् एतत् इदम् अदस् एकद्विपर्यन्तम् एव ग्रहणं करणीयम्। तदनन्तरं युष्मद् अस्मद् भवतु किम् इत्येतेषां ग्रहणं न करणीयम् इत्येव वार्तिककारेणोक्तम्। उदाहरणानि अस्य सूत्रस्य एकवारं पश्यामः। द्वौ द्वौ द्वाभ्यां द्वाभ्यां द्वयोः द्वयोः। यतः पाठस्य अस्य आदौ एव अस्माभिः पठितं यत् द्विशब्दः नित्यं द्विवचनान्तः, अत एव अत्र उदाहरणानि द्विवचनगतानि एव पठितानि। द्वौ द्वि इति नित्यं द्विवचनान्तात् शब्दात् अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमायां द्विवचने औ विभक्तौ द्वि औ इति जाते। विभक्तौ परे त्यदादीनामः इत्यनेन सूत्रेण अकारान्तादेशे कृते द्व औ इति जाते। वृद्धिरेचि इत्यनेन सूत्रेण वृद्धौ द्वौ इति रूपं सिद्धम्। द्वाभ्यां द्वि इति नित्यं द्विवचनान्तात् शब्दात् अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां तृतीया चतुर्थी पञ्चमीनां द्विवचनेषु भ्यां विभक्तौ त्यदादीनामः इत्यनेन सूत्रेण अकारान्तादेशे कृते द्वभ्याम् इति जाते। सुपि च इति सूत्रेण अदन्ताङ्गस्य दीर्घे कृते द्वाभ्याम् इति रूपं सिद्धम्। द्वयोः द्वि इति नित्यं द्विवचनान्तात् शब्दात् अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां षष्ठी सप्तम्यौ द्विवचने ओसि विभक्तौ द्वि ओस् इति जाते। त्यदादीनामः इत्यनेन सूत्रेण अकारान्तादेशे कृते द्व ओस् इति जाते। ओसि च इति सूत्रेण एत्वे कृते द्वे ओस् इति जाते। एचो अयवायावः इत्यनेन सूत्रेण अयादेशे कृते द्वयोः इति रूपं सिद्धम्। पपी
अनन्तरम् इकारान्ता नाम शब्दानां पूर्णे सति अधुना दीर्घ इकारान्तानां शब्दानां अत्र अजन्त पुल्लिंग प्रकरणे पठामः। दीर्घ इकारान्तानां शब्दानां आदौ पपि पातिलोकम् इति पपि अर्थात् सूर्यः पाधातो यापोः किद्वे च इति उणादौ द्वित्वे कित्वे ई प्रत्यये च कृते पूर्वोभ्यासः इत्यनेन सूत्रेण द्वित्वस्य पूर्वाभ्यास अभ्याससंज्ञायां ह्रस्वः इति सूत्रेण ह्रस्वे कृते आतो लोप इति च इत्यनेन आकारस्य लोपे कृते पपि इति जाते कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमैकवचने सुविभक्तौ अनुबंधलोपे सस्य रुत्वे विसर्गे पपीः इति रूपं सिद्धम्। दीर्घाज्जसि च अनुवृत्तिः अत्र सूत्रे प्रथमयोः पूर्वसवर्णः इति सूत्रात् पूर्वसवर्णस्य नादिचि इत्यतः न इचि इत्यनयोः अनुवृत्तौ सूत्रार्थो लभ्यते यत् दीर्घात् परे जसि इचि च पूर्वसवर्णदीर्घो न स्यात् इति। पपि इति शब्दात् कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा द्विवचने औ विभक्तौ पपि औ इति जाते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते तं प्रबाध्य दीर्घाज्जसि च इत्यनेन सूत्रेण पूर्वसवर्णदीर्घनिषेधे कृते पपि औ इति जाते इको यणचि इति सूत्रेण यणि कृते पप्यौ इति रूपं सिद्धम्। अधुना वयं दीर्घाज्जसि च इति सूत्रागत उदाहरणानां अध्ययनं साधनं च कुर्मः। पप्यः पपि इति शब्दात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा बहुवचने जस् विभक्तौ अनुबंधलोपे पपि अस् इति जाते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते तं प्रबाध्य दीर्घाज्जसि च इत्यनेन सूत्रेण पूर्वसवर्णदीर्घे निषेधे कृते इको यणचि इत्यनेन सूत्रेण यणि कृते पप्यस् इति जाते सस्य रुत्वे विसर्गे पप्यः इति रूपं सिद्धम्। हे पपि पपि इति शब्दात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां संबोधने च इति सूत्रेण प्रथमाया एकवचने अपि सुविभक्तौ अनुबंधलोपे सस्य रुत्वे विसर्गे हे पपि इति रूपं सिद्धम्। पपीं पपि इति शब्दात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां द्वितीयैकवचने अं विभक्तौ
पपी अम इति जाते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते तं प्रबाध्य अमिपूर्वः इति सूत्रेण पूर्वरूपे कृते पपीम इति रूपं सिद्धम्। पपीन पपी इति शब्दात् कृत्तद्धत समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां द्वितीयायाः बहुवचने शस् विभक्तौ अनुबंधलोपे पपी अस इति जाते प्रथमयोः पूर्वसवर्णः इत्यनेन सूत्रेण पूर्वसवर्णदीर्घे कृते पपीस इति जाते तस्माच्छसो न पुंसि इत्यनेन सूत्रेण सकारस्य नकारादेशे कृते अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण णकारादेशे प्राप्ते तं प्रबाध्य पदान्तस्य इत्यनेन सूत्रेण निषेधे कृते पपीन इति रूपं सिद्धम्। पपी इति शब्दात् कृत्तद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां तृतीयैकवचने टा विभक्तौ अनुबंधलोपे पपी आ इति जाते इको यणचि इति सूत्रेण यणि कृते पप्या इति रूपं सिद्धम्। पपीभ्याम पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां तृतीयायाः द्विवचने भ्याम विभक्तौ पपीभ्याम इति रूपं सिद्धम्। एवमेव चतुर्थी पंचमी द्विवचने रूपे साधनीये। पपीभिः इति पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां तृतीयायाः बहुवचने भिसि प्रत्यये सस्य ऋत्वे विसर्गे पपीभिः इति रूपं सिद्धम्। पप्पे पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां चतुर्थेक वचने गे विभक्तौ पपी गे इति जाते अनुबंधलोपे पपी ए इति जाते इको यणचि इत्यनेन सूत्रेण यणि कृते पप्ये इति रूपं सिद्धम्। पपीभ्य पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां चतुर्थी बहुवचने भ्यस् विभक्तौ पपी भ्यस् इति जाते सस्य ऋत्वे विसर्गे पपीभ्य इति रूपं सिद्धम्। पप्यः पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां पंचमी षष्ठ्योः एकवचने गसि ज्ञस्योः अनुबंधलोपे पपी अस इति जाते इको यणचि इति सूत्रेण यणि कृते सस्य ऋत्वे विसर्गे पप्यः इति रूपं सिद्धम्। पप्यो पपी पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां षष्ठी सप्तम्योः द्विवचने ओसि विभक्तौ पपी ओस इति जाते इको यणचि इत्यनेन सूत्रेण यणि कृते सस्य ऋत्वे विसर्गे पप्योः इति रूपं सिद्धम्। पप्याम पपी इति शब्दात् कृतद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां षष्ठ्यां बहुवचने आम विभक्तौ पपी आम इति जाते अत्र दीर्घत्वात् न नुट इको यणचि इत्यनेन सूत्रेण यणि कृते
पप्याम इति रूपम सिद्धम। पपी पपी इति शब्दात् कृत्तद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां सप्तम्याम एकवचने गी विभक्तौ अनुबंधलोपे पपी ई इति जाते अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घे कृते पपी इति रूपं सिद्धम्। पपीषु पपी इति शब्दात् कृत्तद्धत समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञायां सप्तम्यां सुपि विभक्तौ अनुबंधलोपे अर्थात् पकारस्य इत्संज्ञायां तस्य लोपे पपी सु इति जाते आदेशप्रत्यययोः इत्यनेन सूत्रेण मूर्धन्यषकारे कृते पपीषु इति रूपं सिद्धम्। एवं वातप्रम्यादयः अर्थात् दीर्घ ईकारांत शब्दानां रूपाणि वातप्रम्यादि पपी रूपाण्येव साधनीयानि इति। नमो नमः।